प्रकाशयेम जगत्सर्वम् इति ध्येयोक्तिं ध्यायं केन्द्रीय संस्कृत विश्वविद्यालयस्य शोधप्रकाशनविभागः एषु दिवसेषु नितरां वेगेन सूक्ष्मेक्षिकया च सह अनेकेषाम् अप्रकाशितपुस्तकानां प्रच्छन्नग्रन्थरत्नानां च प्रकाशनकर्मणि विशेषतः व्यापृतः अस्ति। केन्द्रीय संस्कृत विश्वविद्यालयस्य शोधप्रकाशनविभागीयः निदेशकः एतस्मिन् विषये विज्ञापितवान्। अस्माकं विश्वविद्यालयस्य कुलपतयः प्रकाशयेम जगत्सर्वम् इति उद्घोषणां कृत्वा विशिष्टानां पुस्तकानां प्रकाशनाय ते सन्नद्धाः सन्ति। तदर्थं तैः गतवर्षे प्रकाशनविभागस्य संघटनं कृतं। तस्मात् विभागात् इदानीं वयं नवीनानां पुस्तकानां पुरातनानां च संस्कृतपुस्तकानां प्रकाशने संलग्नाः स्मः। नवीनलेखकाः ये भवन्ति तेषामपि पुस्तकानि प्रकाशितानि स्युः। प्राचीनाः ये ग्रन्थाः सन्ति पूर्वजैः यद्यत् लिखितं तस्यापि प्रकाशनं स्यात्। येषां ग्रन्थानाम् अनुवादः नास्ति संस्कृतग्रन्थानां तेषाम् अनुवादपुरस्सरं प्रकाशनं स्यात्। येषाम् अनुवादाः सन्ति तेषामपि प्रकाशनं स्यात्। इदानीन्तन आधुनिकाः ये लेखकाः सन्ति ते संक्षिप्तग्रन्थान् अपि लिखित्वा अत्र प्रकाशनाय प्रेषयितुं शक्नुवन्ति। यथा 50 पृष्ठात्मकः ग्रन्थः स्यात् लघुग्रन्थः, 100 पृष्ठात्मकः स्यात्, सार्धैकशत पृष्ठात्मकोऽपि स्यात्, अथवा लघुग्रन्थमाध्यमेन विशिष्टविषयाणां बोधः स्यात् संक्षेपेण। एतदर्थम् अस्माभिः एषा परिकल्पना परियोजना आनीता। तावत् प्रोफेसर काशीनाथः न्योपानेवर्यः युवपुस्तकप्रणेतृवर्गम् अथ अनुवादकर्मरतान् च जनान् अपि प्रेरितवान् यत् ते अपि स्वकीयम् उत्कृष्टरचनाजातं प्रकाशनार्थं सम्प्रेषयन्तु इति। संस्कृते अनेके महत्वपूर्णाः ग्रन्थाः भाष्यग्रन्थाः सन्ति, सूत्रग्रन्थाः सन्ति, तेषामपि प्रकाशनं पुनश्च हस्तलिखितग्रन्थानां सम्पादनपुरस्सरमपि प्रकाशनं स्यात् इत्यपि अस्माकं कार्यं विद्यते। इदानीं वयं कुमारिलभट्टस्य श्लोकवार्तिकस्य प्रकाशनाय सन्नद्धाः स्मः। किञ्चित् कालानन्तरं तत् प्रकाशयिष्यामः। प्रज्ञापारमितायाः प्रकाशनं करिष्यामः। यथा बाराहमिहिरः वर्तते तस्य बृहत्संहिता अत्यन्तं महत्वपूर्णग्रन्थः सानुवादं तस्य ग्रन्थस्य प्रकाशनं विधीयते। एवमेव अनेके ग्रन्थाः अस्माकं सन्ति तेषां सर्वेषामपि प्रकाशनम् इदानीम् अस्माभिः क्रियते। अहं निवेदयामि लेखकान्, सम्पादकान्, अनुवादकांश्च यत्र कुत्रापि उपविश्य भवन्तः भवत्यश्च कार्यं कर्तुं शक्नुवन्ति। ग्रन्थान् विलिख्य अत्र प्रेषयन्तु। वयं सद्यः मुद्रणाय प्रेषयिष्यामः।